ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोतयिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयुषुः शिवतमा शिवम् बभूवते धनुः शिवासरव्याया तवतया नो रुद्रमृडय याते रुद्रशिवातनोरघोरापापकासिने तया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसेः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् गुरुमाहि गुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिसाक्षावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असद अध्यवोचदधिभक्ता प्रथमो दैव्याभिषको अहीकुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणभुत बभ्रुस्सु मङ्गलः ते चेमागुम् रुद्रा अभितो दिक्षु सिता सहस्रसो वैशागुम्भेण ईमहे असव्योपसर्पति नीलग्रे भाविलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सधुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रमुञ्च धन्वनस्त्वमभयो रात्रियोर्ज्याम् याश्च ते हस्तयिषवः पराता भगवो वप अवतत्य धनुस्त्वगुम् सहस्राक्षस्य ते शुधे निशीर्य शैल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् भूत अनेशन्नः शेषव आभुरस्य निषङ्गदिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय दुष्टवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् नृणक्तो विश्वतः अथो य इषुदिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय विशिमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्द्राणाम् पतये नमो नमो हरिकेशायोपभीतिरे कुष्ठानाम् पतये नमो नमो भवस्य हेच्यै जगताम् पतये नमो नमो रुद्राय तथा विनेक्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वदानाम् पतये नमो नमः रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्येनाम् पतये नमो नमः कृत्रभीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्थेनानाम् पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायोनाम् पतये नमो नमो निचेरवे परिचयारण्यानाम् पतये नमो नमः सृकाभिभ्यो जिगागुंसद्भ्यो मुष्णताम् पतये नमो नमोऽसि मद्भ्यो नक्तञ्जरभ्रप्रगृन्तानाम् पतये नमो नमः उष्णेचिने गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमद्भ्यो दन्द्वाभिभ्यश्च वो नमो नम आतन्पानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानि
प्राणेभ्यश्च वो नमः स्वपद्भ्यो जाग्रद्भिश्च वो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः व्याधिनेभ्यो विविद्यन्तीभ्यश्च वो नमः उगणाभ्यस्तृगुम्भरीभ्यश्च वो नमो वृक्षेभ्यो कृत्सपदिभ्यश्च वो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यः रथपतिभ्यश्च वो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः इषुगुर्भ्यो दन्वगुर्भ्यश्च वो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमः स्वभ्यः स्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शपिभिष्टाय च नमो मेधुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आसवेशाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च पुत्र्याय। ॐ जय शिव ओंकारा प्रभु हरि शिव ओंकारा ब्रह्मा विष्णु सदा शिव ब्रह्मा विष्णु सदा शिव अर्धांगी धारा ॐ जय शिव ओंकारा ॐ जय शिव ओंकारा प्रभु हरि शिव ओंकारा ब्रह्मा विष्णु सदा शिव ब्रह्मा विष्णु सदा शिव अर्धांगी धारा ॐ जय शिव